मारुति कवचम्। ॐ नमो भगवते विचित्रवीर हनुमते प्रलयकालानलप्रभाप्रज्वलनाय प्रतापवज्रदेहाय अञ्जनीगर्भसम्भूताय प्रकटविक्रम वीरदैत्यदानवयक्ष रक्षोगणग्रहवन्दनाय भूतग्रहवन्दनाय प्रेतग्रहवन्दनाय पिशाचग्रहवन्दनाय शाकिनी डाकिनी ग्रहवन्दनाय काकिनी कामिनी ग्रहवन्दनाय ब्रह्मग्रहवन्दनाय ब्रह्मराक्षसग्रहवन्दनाय चोरग्रहवन्दनाय मारीग्रहवन्दनाय एहि एहि आगच्छ आगच्छ आवेशय आवेशय मम हृदय प्रवेशय प्रवेशय स्फुर स्फुर प्रस्फुर प्रस्फुर सत्यं कथय व्याघ्रमुखवन्दनः सर्पमुखवन्दनः राजमुखवन्दनः राजमुखवन्दनः नारीमुखवन्दनः सभामुखवन्दनः शत्रुमुखवन्दनः सर्वमुखवन्दनः लङ्काप्रासादभञ्जनः अमुकं मे वशमानाय क्लीं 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 ह्रीं श्रीं श्रीं राजानं वशमानाय श्रीं ह्रीं क्लीं स्त्रिये आकर्षय आकर्षय शत्रून् मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे खे श्रीरामचन्द्राज्ञया मम कार्यसिद्धिं कुरु कुरु। ॐ ह्रां ह्रीं ह्रूं ह्रें ह्रौं हं फट् स्वाहा। विचित्रवीर हनुमन् मम सर्वशत्रून् भस्मीकुरु कुरु हन हन ॐ फट् स्वाहा। ॐ नमो भगवते विचित्रवीर हनुमते प्रलयकालानल प्रभाप्रज्वलनाय प्रतापवज्रदेहाय अञ्जनीगर्भसम्भूताय प्रकटविक्रम वीरदैत्यदानव यक्षरक्षोगणग्रहवन्दनाय भूतग्रहवन्दनाय प्रेतग्रहवन्दनाय पिशाचग्रहवन्दनाय शाकिनी डाकिनी ग्रहवन्दनाय काकिनी कामिनी ग्रहवन्दनाय ब्रह्मग्रहवन्दनाय ब्रह्मराक्षसग्रहवन्दनाय चोरग्रहवन्दनाय मारीग्रहवन्दनाय एहि एहि आगच्छ आगच्छ आवेशय आवेशय मम हृदये प्रवेशय प्रवेशय स्फुर स्फुर प्रस्फुर प्रस्फुर सत्यं कथय व्याघ्रमुखवन्दनः सर्पमुखवन्दनः राजमुखवन्दनः राजमुखवन्दनः नारीमुखवन्दनः सभामुखवन्दनः शत्रुमुखवन्दनः सर्वमुखवन्दनः लङ्काप्रासादभञ्जनः अमुकं मे वशमानय क्लीं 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 ह्रीं श्रीं श्रीं राजानं वशमानय श्रीं क्लीं ह्रीं स्त्रिय आकर्षय आकर्षय शत्रून् मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे खे श्रीरामचन्द्राज्ञया मम कार्यसिद्धिं कुरु कुरु। ॐ ह्रां ह्रीं ह्रूं ह्रें ह्रौं हं फट् स्वाहा। विचित्रवीर हनुमन् मम सर्वशत्रून् भस्मीकुरु कुरु हन हन हुं फट् स्वाहा। ॐ नमो भगवते विचित्रवीर हनुमते प्रलयकालानल प्रभाप्रज्वलनाय प्रतापवज्रदेहाय अञ्जनीगर्भसम्भूताय प्रकटविक्रम वीरदैत्यदानव यक्षरक्षोगणग्रहवन्दनाय भूतग्रहवन्दनाय प्रेतग्रहवन्दनाय पिशाचग्रहवन्दनाय शाकिनी डाकिनी ग्रहवन्दनाय काकिनी कामिनी ग्रहवन्दनाय ब्रह्मग्रहवन्दनाय ब्रह्मराक्षसग्रहवन्दनाय चोरग्रहवन्दनाय मारीग्रहवन्दनाय एहि एहि आगच्छ आगच्छ आवेशय आवेशय मम हृदये प्रवेशय प्रवेशय स्फुर स्फुर प्रस्फुर प्रस्फुर सत्यं कथय व्याघ्रमुखवन्दनः सर्पमुखवन्दनः राजमुखवन्दनः राजमुखवन्दनः नारीमुखवन्दनः सभामुखवन्दनः शत्रुमुखवन्दनः सर्वमुखवन्दनः लङ्काप्रासादभञ्जनः अमुकं मे वशमानय क्लीं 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 ह्रीं ह्रीं श्रीं श्रीं राजानं वशमानय
श्रीं क्लीं ह्रीं स्त्रियाकर्षय आकर्षय शत्रुन्मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे श्रीरामचन्द्राज्ञया मम कार्यसिद्धिं कुरु। ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं हट् फट् स्वाहा विचित्रवीर हनुमन् मम सर्वशत्रून् भस्मीकुरु हन् हन् हुं फट् स्वाहा। ॐ नमो भगवते विचित्रवीर हनुमते प्रलयकालानल प्रभाप्रज्वलनाय प्रतापवज्रदेहाय अंजनीगर्भसम्भूताय प्रकटविक्रम वीरदैत्यदानव यक्षरक्षोगण ग्रहबन्धनाय भूतग्रहबन्धनाय प्रेतग्रहबन्धनाय पिशाचग्रहबन्धनाय शाकिनी डाकिनी ग्रहबन्धनाय काकिनी कामिनी ग्रहबन्धनाय ब्रह्मग्रहबन्धनाय ब्रह्मराक्षसग्रहबन्धनाय चोरग्रहबन्धनाय मारीग्रहबन्धनाय एहि एहि आगच्छ आगच्छ आवेशय आवेशय मम हृदय प्रवेशय प्रवेशय स्फुर स्फुर प्रस्फुरः प्रस्फुरः सत्यं कथय व्याघ्रमुखबन्धनं सर्वमुखबन्धनः राजमुखबन्धनः राजमुखबन्धनः नारीमुखबन्धनः सभामुखबन्धनः शत्रुमुखबन्धनः सर्वमुखबन्धनः लङ्काप्रासादभञ्जनः अमुखं मे वशमानय क्लीं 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 ह्रीं श्रीं श्रीं राजानं वशमानय ह्रीं क्लीं ह्रीं श्रीं स्त्रिय आकर्षय आकर्षय शत्रुन्मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे श्रीरामचन्द्राज्ञया मम कार्यसिद्धिं कुरु। ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं हट् फट् स्वाहा विचित्रवीर हनुमन् मम शत्रुवर्षन् भस्मीं कुरु हन् हन् हुं फट् स्वाहा। ॐ नमो भगवते विचित्रवीर हनुमते प्रलयकालानल प्रभाप्रज्वलनाय प्रतापवज्रदेहाय अंजनीगर्भसम्भूताय प्रकटविक्रम वीरदैत्यदानव यक्षरक्षोगण ग्रहबन्धनाय भूतग्रहबन्धनाय प्रेतग्रहबन्धनाय पिशाचग्रहबन्धनाय शाकिनी डाकिनी ग्रहबन्धनाय काकिनी कामिनी ग्रहबन्धनाय ब्रह्मग्रहबन्धनाय ब्रह्मराक्षसग्रहबन्धनाय चोरग्रहबन्धनाय मारीग्रहबन्धनाय एहि एहि आगच्छ आगच्छ आवेशय आवेशय मम हृदय प्रवेशय प्रवेशय स्फुरः स्फुरः प्रस्फुरः प्रस्फुरः सत्यं कथय व्याघ्रमुखबन्धनः सर्वमुखबन्धनः राजमुखबन्धनः राजमुखबन्धनः नारीमुखबन्धनः सभामुखबन्धनः शत्रुमुखबन्धनः सर्वमुखबन्धनः लङ्काप्रासादभञ्जनः अमुकं मे वशमानय क्लीं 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 ह्रीं श्रीं श्रीं राजानं वशमानय श्रीं ह्रीं क्लीं स्त्रिय आकर्षय आकर्षय शत्रुन्मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे श्रीरामचन्द्राज्ञया मम कार्यसिद्धिं कुरु। ॐ ह्रां ह्रीं ह्रूं ह्रीं ॐ फट् स्वाहा विचित्रवीर हनुमन् मम शरशत्रुन् भस्मीकुरु हन् हन् हुं फट् स्वाहा। ॐ नमो भगवते विचित्रवीर हनुमते प्रलयकालानल प्रभाप्रज्वलनाय प्रतापवज्रदेहाय अंजनीगर्भसम्भूताय प्रकटविक्रम वीरदैत्यदानव यक्षरक्षोगणग्रहबन्धनाय भूतग्रहबन्धनाय प्रेतग्रहबन्धनाय पिशाचग्रहबन्धनाय शाकिनी डाकिनी ग्रहबन्धनाय काकिनी कामिनी ग्रहबन्धनाय ब्रह्मग्रहबन्धनाय ब्रह्मराक्षसग्रहबन्धनाय चोरग्रहबन्धनाय मारीग्रहबन्धनाय एहि एहि आगच्छ आगच्छ आवेशय आवेशय मम हृदय प्रवेशय प्रवेशय स्फुर स्फुर प्रस्फुर प्रस्फुरः सत्यं कथय व्याघ्रमुखबन्धनः सर्पमुखबन्धनः
राजमुखवन्दनः राजमुखवन्दनः नारीमुखवन्दनः समामुखवन्दनः शत्रुमुखवन्दनः सर्वमुखवन्दनः लङ्काप्रासादभञ्जनः अमुकं मे वशमानय क्लीं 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 ह्रीं श्रीं श्रीं राजानं वशमानय श्रीं क्लीं क्लीं क्षत्रिय आकर्षय आकर्षय शत्रुन्मर्दय मर्दय मारय मारय चूर्णय चूर्णय हे हे श्रीरामचन्द्राज्ञया मम कार्यसिद्धिं कुरु कुरु। ॐ ह्रां ह्रीं ह्रूं ह्रीं हों फट् स्वाहा विचित्रवीर हनुमन् मम सर्वशत्रून् भस्मीकुरु। हन हन हों फट् स्वाहा। ॐ नमो भगवते विचित्रवीर हनुमते प्रलयकालानलप्रभाप्रज्वलनाय प्रतापवज्रदेहाय अञ्जनीगर्भसम्भूताय प्रकटविक्रम वीरदैत्यदानवयक्ष रक्षोगणग्रहवन्दनाय भूतग्रहवन्दनाय प्रेतग्रहवन्दनाय पिशाचग्रहवन्दनाय शाकिनी डाकिनी ग्रहवन्दनाय काकिनी कामिनी ग्रहवन्दनाय ब्रह्मग्रहवन्दनाय ब्रह्मराक्षसग्रहवन्दनाय चौरग्रहवन्दनाय मारीग्रहवन्दनाय एहि एहि आगच्छ आगच्छ आवेशय आवेशय मम हृदय प्रवेशय प्रवेशय स्फुर स्फुर प्रस्फुर प्रस्फुर सत्यं कथय। व्याघ्रमुखवन्दनः सर्वमुखवन्दनः राजमुखवन्दनः राजमुखवन्दनः नारीमुखवन्दनः सभामुखवन्दनः शत्रुमुखवन्दनः सर्वमुखवन्दनः लङ्काप्रासादभञ्जनः अमुकं मे वशमानय क्लीं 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 ह्रीं श्रीं श्रीं राजानं वशमानय श्रीं ह्रीं क्लीं स्त्रिय आकर्षय आकर्षय शत्रुन्मर्दय मर्दय मारय मारय चूर्णय चूर्णय हे हे श्रीरामचन्द्राज्ञया मम कार्यसिद्धिं कुरु कुरु। ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रों फट् स्वाहा विचित्रवीर हनुमन् मम शत्रुन् भस्मीकुरु कुरु। हन हन हों फट् स्वाहा। ॐ नमो भगवते विचित्रवीर हनुमते प्रलयकालानल प्रभाप्रज्वलनाय प्रतापवज्रदेहाय अञ्जनीगर्भसम्भूताय प्रकटविक्रम वीरदैत्यदानवयक्ष रक्षोगणग्रहवन्दनाय भूतग्रहवन्दनाय प्रेतग्रहवन्दनाय पिशाचग्रहवन्दनाय शाकिनी डाकिनी ग्रहवन्दनाय काकिनी कामिनी ग्रहवन्दनाय ब्रह्मग्रहवन्दनाय ब्रह्मराक्षसग्रहवन्दनाय चौरग्रहवन्दनाय मारीग्रहवन्दनाय एहि एहि आगच्छ आगच्छ आवेशय आवेशय मम हृदय प्रवेशय प्रवेशय स्फुर स्फुर प्रस्फुर प्रस्फुर सत्यं कथय। व्याघ्रमुखवन्दनः सर्वमुखवन्दनः राजमुखवन्दनः राजमुखवन्दनः नारीमुखवन्दनः सभामुखवन्दनः शत्रुमुखवन्दनः सर्वमुखवन्दनः लङ्काप्रासादभञ्जनः अमुकं मे वशमानय क्लीं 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 ह्रीं ह्रीं श्रीं श्रीं राजानं वशमानय श्रीं ह्रीं क्लीं स्त्रिय आकर्षय आकर्षय शत्रुन्मर्दय मर्दय मारय मारय चूर्णय चूर्णय हे हे श्रीरामचन्द्राज्ञया मम कार्यसिद्धिं कुरु कुरु। ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रों फट् स्वाहा विचित्रवीर हनुमन् मम सर्वशत्रून् भस्मीकुरु कुरु। हन हन हों फट् स्वाहा। ॐ नमो भगवते विचित्रवीर हनुमते प्रलयकालानल प्रभाप्रज्वलनाय प्रतापवज्रदेहाय अञ्जनीगर्भसम्भूताय प्रकटविक्रम वीरदैत्यदानवयक्ष रक्षोगणग्रहवन्दनाय भूतग्रहवन्दनाय प्रेतग्रहवन्दनाय पिशाचग्रहवन्दनाय शाकिनी डाकिनी ग्रहवन्दनाय काकिनी कामिनी ग्रहवन्दनाय ब्रह्मग्रहवन्दनाय ब्रह्मराक्षसग्रहवन्दनाय चौरग्रहवन्दनाय मारीग्रहवन्दनाय एहि एहि आगच्छ आगच्छ आवेशय आवेशय
मम हृदय प्रवेशय प्रवेशय स्फुर स्फुर प्रस्फुर प्रस्फुर सत्यं कथय व्याघ्रमुखबन्धनः सर्पमुखबन्धनः राजमुखबन्धनः राजमुखबन्धनः नारीमुखबन्धनः सभामुखबन्धनः शत्रुमुखबन्धनः सर्वमुखबन्धनः लङ्काप्रासादभञ्जनः अमुकं मे वशमानय क्लीं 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 ह्रीं श्रीं श्रीं राजानं वशमानय श्रीं ह्रीं क्लीं स्त्रिये आकर्षय आकर्षय शत्रुन्मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे खे श्रीरामचन्द्राज्ञया मम कार्यसिद्धिं कुरु कुरु। ओम ह्रां ह्रीं ह्रूं ह्रीं फट् स्वाहा विचित्रवीर हनुमन् मम शत्रुन् भस्मीकुरु कुरु हन् हन् ओम फट् स्वाहा। ओम नमो भगवते विचित्रवीर हनुमते प्रलयकालानल प्रभाप्रज्वलनाय प्रतापवज्रदेहाय अंजनी गर्भसम्भूताय प्रकट विक्रम वीर दैत्य दानव यक्ष रक्षोगण ग्रह बंधनाय भूतय ग्रह बंधनाय प्रेतय ग्रह बंधनाय पिशाच ग्रह बंधनाय शाकिनी डाकिनी ग्रह बंधनाय काकिनी कामिनी ग्रह बंधनाय ब्रह्म ग्रह बंधनाय ब्रह्म राक्षस ग्रह बंधनाय चोरय ग्रह बंधनाय मारी ग्रह बंधनाय एहि एहि आगच्छ आगच्छ आवेशय आवेशय मम हृदय प्रवेशय प्रवेशय स्फुर स्फुर प्रस्फुर प्रस्फुर सत्यं कथय व्याघ्रमुखबन्धनः सर्पमुखबन्धनः राजमुखबन्धनः राजमुखबन्धनः नारीमुखबन्धनः सभामुखबन्धनः शत्रुमुखबन्धनः सर्वमुखबन्धनः लङ्काप्रासादभञ्जनः अमुकं मे वशमानय क्लीं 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 ह्रीं श्रीं श्रीं राजानं वशमानय श्रीं क्लीं क्लीं स्त्रिय आकर्षय आकर्षय शत्रुन्मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे खे श्रीरामचन्द्राज्ञया मम कार्यसिद्धि कुरु कुरु कुरु। ओम ह्रां ह्रीं ह्रूं ह्रीं ह्रौं फट् स्वाहा विचित्रवीर हनुमन् मम सर्वशत्रून् भस्मीकुरु कुरु हन् हन् ओम फट् स्वाहा। ओम नमो भगवते विचित्रवीर हनुमते प्रलयकालानल प्रभाप्रज्वलनाय प्रतापवज्रदेहाय अंजनी गर्भसम्भूताय प्रकट विक्रम वीर दैत्य दानव यक्ष रक्षोगण ग्रह बंधनाय भूतय ग्रह बंधनाय प्रेतय ग्रह बंधनाय पिशाच ग्रह बंधनाय शाकिनी डाकिनी ग्रह बंधनाय काकिनी कामिनी ग्रह बंधनाय ब्रह्म ग्रह बंधनाय ब्रह्म राक्षस ग्रह बंधनाय चोरय ग्रह बंधनाय मारी ग्रह बंधनाय एहि एहि आगच्छ आगच्छ आवेशय आवेशय मम हृदय प्रवेशय प्रवेशय स्फुर स्फुर प्रस्फुर प्रस्फुर सत्यं कथय व्याघ्रमुखबन्धनः सर्पमुखबन्धनः राजमुखबन्धनः राजमुखबन्धनः नारीमुखबन्धनः सभामुखबन्धनः शत्रुमुखबन्धनः सर्वमुखबन्धनः लङ्काप्रासादभञ्जनः अमुकं मे वशमानय क्लीं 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 ह्रीं श्रीं श्रीं राजानं वशमानय श्रीं ह्रीं क्लीं स्त्रिय आकर्षय आकर्षय शत्रुन्मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे खे श्रीरामचन्द्राज्ञया मम कार्यसिद्धिं कुरु कुरु। ओम ह्रां ह्रीं ह्रूं ह्रीं ह्रौं ॐ फट् स्वाहा विचित्रवीर हनुमन् मम सर्वशत्रून् भस्मीकुरु कुरु हन् हन् ॐ फट् स्वाहा। एकादशशतवारं जपित्वा सर्वशत्रून् वशमानयति नान्यथा इति श्रीमारुतिकवचं सम्पूर्णम्।